उद्यन् अद्य मित्रमः आरोहन्नुत्तरां दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय। उद्यन् अद्य मित्रमः आरोहन्नुत्तरां दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय। उद्यन् अद्य मित्रमः आरोहन्नुत्तरां दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय। उद्यन् अद्य मित्रमः आरोहन्नुत्तरां दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय। उद्यन् अद्य मित्रमः आरोहन्नुत्तरां दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय। उद्यन् अद्य मित्रमः आरोहन्नुत्तरां दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय। उद्यन् अद्य मित्रमः आरोहन्नुत्तरां दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय। उद्यन् अद्य मित्रमः आरोहन्नुत्तरां दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय। उद्यन् अद्य मित्रमः आरोहन्नुत्तरां दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय। उद्यन् अद्य मित्रमः आरोहन्नुत्तरां दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय। उद्यन् अद्य मित्रमः आरोहन्नुत्तरां दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय।